प्रातः स्मरामि तव शङ्करि वक्त्रपद्मं कान्तालकं मधुरमन्दहसं प्रसन्नं काश्मीरदर्पमृगनाभिसल्ललाटं लोकत्रयाभयचारुविलोचनाढ्यम् प्रातर्भजामि तव शङ्करि हस्तरुन्दं माणिक्यहिमवलयादिविभूषणाढ्यम् घण्टातिशूलकरवालसुपुस्तखेट पात्रोत्तमागढ मरुल्लसितं मनोज्ञम् प्रातर्नमामि तव शङ्करि पादपद्मं पद्मोभवादि सुमनोगणसेव्यमानम् मञ्जूक्वनत्कनकनूपुरराजमानं नन्दारुरुन्द सुरवीरुधमार्यरुद्धम् प्रातस्तुवे च तव शङ्करि दिव्यमूर्तिं कादम्बकाननगतां करुणारसाद्रिं कल्याणधाम नवनीरदनिलभासां पञ्चास्यानलसितां परमार्तिहन्त्रीम् प्रातर्वदामि तव शङ्करि दिव्यनामं शाकम्भरीति ललितेति शतेक्षणेति दुर्गेति दुर्गं महासुरनाशिनीति श्रीमङ्गलेति कमलेति महेश्वरीति यः श्लोकपञ्चकमिदं पठति प्रभाते शाकम्भरी प्रियकरं दुरितौघनाशम् तस्मै ददाति शिवदावन शङ्करी सा विद्यां प्रजां श्रियमुदारमतिं सुकीर्तिम्।